श्री गणेश कवचम्। श्री गणेशाय नमः। गौर्युवाच एषोऽति चपलो दैत्यान् बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम। दैत्यानानाविधा दुष्टः साधु देवद्रुःखला। अतोऽस्य कण्ठे किञ्चित् त्वं रक्षार्थं बद्धुमर्हसि। मुनिरुवाच अथ ध्यानं ध्यायेत सिंहहतं विनायकममुं दिग्बाहुमद्य युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धितं। द्वापारे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं सिताङ्गरुचिरं सर्वार्थदं सर्वदा। अथ कवचं विनायकः शिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्यष्टोष्ठपल्लवो। जिह्वां पातु गणक्रीडश्चिबुकं गिरिजासुतः। वाचं विनायकः पातु दन्तान् रक्षतु विघ्नः। श्रवणोपाशपाणिस्तु नासिकां चिन्तितार्थदः। गणेशस्तु मुखं कण्ठं पातु देवो गणञ्जयः। स्कन्धो पातु गजस्कन्धः स्तनो विघ्नविनाशनः। हृदयं गणनाथस्तु हैरम्बो जठरं महान्। धराधरः पातु पार्श्वो पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। घनक्रीडो जानुसंज्ञे ऊरु मङ्गलमूर्तिमान्। एकदन्तो महाबुद्धिः पादो गुल्फो सदावतु। क्षिप्रप्रसादनो बाहु पाणिआशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तं पीयतस्थानं धूम्रकेतुः सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धिश आग्नेयां सिद्धिदायकः। दक्षिणास्यामुमापुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताव्यात् वायव्यां गजकर्णकः। कौबेर्यां निधिपः पाया दिशान्यामीशनन्दनः। दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु विघ्नरतः। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजः सत्त्वतमः स्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जा कीर्ति तथा कुलं। विपुर्धनं च धान्यं च गृहान् दारान् सुतान् सखीन्। सर्वायुधधरः पौत्रान्
मयूरेशोऽवतात् सदा कपिलो जाधिकं पातु गजाश्वान् विकटोऽवतु भूर्जपत्रे लिखितवेदं यः कण्ठे धारयेत् सुधीः न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत्यस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेत्यस्तु विजयं चाप्नुयात् द्रुतम् मारणोच्चाटकाकर्ष स्तम्भमोहन कर्मणि सप्तवारं जपेदेतत् दिनानामेकविंशतिं तत्फलं वाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेतावद्दिनानि यः कारागृहगतं सद्यो राज्ञावध्यं च मोचयेत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजसं वशं नीत्वा प्रकृतिश्च सभां जयेत् इदं गणेशकवचं कश्यपेन समीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धितं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् यस्यानेन कृता रक्षा न बाधास्य भवेत् क्वचित् राक्षसासुरवेताल दैत्यदानवसम्भवा इति श्रीगणेशपुराणे उत्तरखण्डे बालक्रीडायां श्रीगणेशकवचं सम्पूर्णम्।